तमाधारे मूले सहसमययालास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदय विधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनक जननी मज्जगदिदम् गतैर्माणिक्यत्वं गगनमणिभिश्चान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाचूर्णशबलं चन्द्रशकलम् धनुषौ नासीरं किमिति न निबध्नाति दिशणाम् धुनोतुध्वान्तं न स्थूलितदणितेन्दीवरवनम् घनस्निग्धं श्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये बलमधनवाटी विटपिनाम् तनोतु क्षेमं नस्तव वदन सौन्दर्यलहरी परीवाह स्रोतशरणिरिव सीमन्तशरणिः वहन्ति सिन्दूरं प्रबलकबरी भारतिमिरा द्विषां बृन्दैर्बन्दीकृतमिव नवीनार्ककिरणम् अराळै स्वाभाव्यादळिकलभश्रीभिरलकैः परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दसनरुचि किञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहन चक्षुर्मधुलिहः ललाटं लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलम् विपर्यासन्यासादुभयमपि सम्भूय च मिदः सुधालेपस्यूतिः परिणमतिराकाहि मकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् धनुर्मन्ये सव्येतरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहसूते सव्यं तव नयनमर्कात्मकतया त्रिया मां वामन्ते सृजतिरजनी नायकतया तृतीया ते दृष्टिर्दरदलित हेमाम्बुजरुचि समाधत्ते सन्ध्यां दिवश निशयोरन्तरचरी विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तभकमकरन्दैकरसिकम् कटाक्षव्याक्षेपभ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गादलिकनयनं किञ्चिदरुणम्